నారాయణీయం 78వ దశకం బలరామ వివాహం. త్రిదశవర్ధకి వర్ధిత కౌశలం త్రిదశ దత్త సమస్త విభూతిమత్ జలధి మధ్యగతం త్వమభూషయో నవపురం వపురంచితరోచిషా తదుషిరేవత భూభృతిరేవతీం అలభృతే తనయాం విధిశాసనాత్ महितमुत्सवघोषमपूपुषः समुदितैर्मुदितैः सह यादवैः अत विदर्भसुतां खलु रुक्मिणीं प्रणयिनीं त्वयि देव सहोदरः स्वयमदित्सदचेदि महीभुजे स्वतमसा तमसाधुमुपाश्रयन् चिरधृतप्रणया त्वयि बालिका सपदि काङ्क्षितभङ्गसमाकुला तव निवेदयितुं द्विजमादिशत् स्वकदनं कदनङ्गविनिर्मितं द्विजसुतोऽपि चतुर्णमुपाययौ तव पुरं हि दुरासदं मुदमवाप च सादरपूजितः स भवतापहृता स्वयं स च भवन्तमवोचनकुण्डिने नृपसुता खलु राजति रुक्मिणी त्वयि समुत्सुकया निजधीरता रहितया हितया प्रहितोऽस्म्यहं तव हृतोऽस्मि पुरैव गुणैरहं हरति मां किल चेदि नृपोऽधुना अयि कृपालय पालय मामिति प्रजगदे जगदेकपतेतया असरणां यदि मां त्वमुपेक्षसे सपति जीवितमेव जहाम्यहम् इति गिरासुतनोरतनोद्भृशं सुहृदयं हृदयं तव कातरम् अकथयस्वम् अतैनमये सखे तदधिका मम मन्मथवेदना नृपसमक्षमुपेत्य हराम्यहं तदयितां दयितामसि ते क्षणां समुदितेन च तेन समं तदा रथगतो लघुकुण्डिनमेयिवान् गुरुमरुत्पुरनायक मे भवान् वितनुतां तनुतां निखिलापदां गुरुवायूरप्पा चरणं सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा।